Om Shri Bhagavan. Gurubhyo Namaha. Harshendra, Om Shri start. Om Shri Gurubhyo Namaha. अथ द्वितीयोऽध्याय सांख्ययोगः संजय उवाच तं तथा कृपयाविष्टुम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदन Madhusudanaha. मधुसूदनः उतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् Shri Bhagavanuvacha. श्रीभगवानुवाच कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनाजजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यम् मास्मगम पार्थ न एतत्त्वयुपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्मं शङ्के द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजारावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तं वैक्षमपि यलोके हत्वा कामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिर प्रतिग्धान् न चैतद्विद्मः कतरन्नो गरीय न चैतद्विद्मः कतरन्नो गरीयः यत्मजेम यत्त्वजेम यदि वा नो जयेयुः यामेव हत्वा न जिजीविषाम ते एव स्थितः प्रमुखे धार्तराष्ट्रा कार्पण्यदोष पवतः पृच्छामि त्वाम् पृच्छावित्मां धर्मसम्मूढचेता यानेव हत्वा यच्छ्रेय यश्रेण यश्रेह यच्छ्रेयस्यान्निश्चितम् यश्रेह अस्तम् यच्छ्रेयस्यान्निश्चितम् ब्रूहि तन्मे यश्रेहं यस्य चन् ब्रूहि तन्मे शिष्यस्तेऽहम् शिष्यसेऽहं साधि मां त्वां प्रथमम् Very good. Okay. Very good, Harshendra. Thank you, ma'am. Nice. You have to practice very nicely.